कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनं यया स्पष्टमष्टविधयोगचर्यया पुष्टया सुतव तुष्टिमाप्नुयां ब्रह्मचर्यदृढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्दरमनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादतापहृद्यास्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतो धारयेम दिषणा मुहुर्मुहुः तेन भक्तिरसमन्दरात्रदाम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपु सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरता स्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता कृतात्मनां सान्द्रमोदरसरूपमान्दरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिता पुनरतः परिच्युतो आरभे मयि च धारणादिकम् इत्थमभ्यसननिर्भरोलसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवते त्वत्समाधिविजये तु यः पुनः मंशुमोक्षरसिकक्रमेण वा योगवश्यमनिलं षडाश्रयैः उन्नयत्यजसुषुम्ननाशनैः लिङ्गदेहमपि सन्ध्यजन्त्यतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोकपुतुकीतुमूर्धतः साधमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोतमकरालये यदा शेषवक्त्रदगनोष्मनाद्यते यीयते भवसुपाश्रयस्तदा वेदसपदमथ पुरैव वा तत्र वा तव पदे तवावसन्ने प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षुतिपयो महो निलद्यो महत् प्रकृतिसप्तकावृत्तिः तत्तदात्मकतया विशन्सुखी याति ते पदमनावृतं विभो अच्छिरादिगतिमीदृशीं वृजन्ने व्युच्चितिं न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयाने उच्चरन्दमनिलेश पाहि माम्।